हिमालयकृत श्रीशिवस्तोत्रम् श्रीगणेशाय नमः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदो अनन्तः सर्वसंहारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतः प्रकृतिश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिः तत्तद्रूपं विपर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यापाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च विद्यांश्च विदुषां गुरुः मृत्युञ्जयो मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदाङ्गपारगः विदुषां जनकस्त्वं च विद्यां च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागादिदेवित्वं तत्कर्ता तद्गुरु स्वयम् अहो सरस्वती बीजं कस्त्वा स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रः तस्थौ धृत्वा पदाम्बुजम् तत्रोवास तमाबोध्य चावरुह्य वृषाच्यवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेत् भार्यां सुशीलां सुमनोहरं चिरकालगतं वस्तु लभते सहसा ध्रुवम् राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपोते विषादने रणमध्ये महाभीते हिंस्रजन्तु समन्विते सर्वतो मुच्यते शङ्करस्य प्रसादतः इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे हिमालयकृतं शिवस्तोत्रम्